श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवम् यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं लक्ष्मीनादसमारम्भां नादयामुनमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां यो नित्यमच्युतपदाम्बुजयुग्मरुक्मा व्यामोहतस्तदितराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य शरणौ शरणं प्रपद्ये। मातापिता युवतयस्तनया विभूतिः सर्वं यदेव नियमेन मदन्वयानाम् आद्यस्य न कुलपतेर्वकुलाभिरामं श्रीमत्तदङ्घ्रियुगलं प्रणमामि मूर्ध्ना भूतं सरश्च महदाह्वयभट्टनाथ श्रीभक्तिसारकुलशेखरयोगिवाहानं भक्ताङ्घ्रिरेणुपरकालयतीन्द्रमिश्राणं श्रीमत्पराङ्कुशमुनिं प्रणतोऽस्मि नित्यम्। पितामहस्यापि पितामहाय प्राचेतसादे च फलप्रदाय श्रीभाष्यकारोत्तमदेशिकाय श्रीशैलपूर्णाय नमो नमस्तात्। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विरदवक्त्राद्या पारिषद्या परस्यतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। अभङ्गुरकलादानस्थूललक्षत्वमीयुषे तुङ्गाय महसे तस्मै तुरङ्गाय मुखे नमः। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलं। वाल्मीकेर्मुनिसिंहस्य कवितावनचारिणः शृण्वन् रामकथानादं को न याति पराङ्गतिं। यः पिबन् सततं रामचरितामृतसागरम् अतप्तस्तं मुनिं वन्दे प्राचेतसमकल्मषम्। गोष्पदीकृतवाराशिं मशकीकृतराक्षसं रामायणमहामाला रत्नं वन्दे नीलात्मजम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम्। आमीशीकृतमार्ताण्डं गोष्पदीकृतसागरं तृणीकृतदशग्रीवमाञ्जनेयं नमाम्यहम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। उल्लङ्घ्य सिन्धोः सलिलं सलीलं यस्योहवन्किं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम्। आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीय विग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनं। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकं। मारुतिं नमत राक्षसान्तकं। वेदवेद्ये परे पुंसि जाते दशरथात्मजे वेदप्राचेतसादासि साक्षात् रामायणात्मना चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं। शृण्वन् रामायणं भक्त्या यः पादं पदमेव वा न याति ब्रह्मणस्तानुं ब्रह्मणा पूज्यते सदा। वाल्मीकिगिरिसम्भूता रामसागरगामिनी पुनाति भुवनं पुण्या रामायणमहानदी। श्लोकसारसमाकीर्णं सर्गकल्लोलसङ्कुलं काण्डग्राहमहामीनं वन्दे रामायणार्णवम्। यः कर्णाञ्जलिं सम्पुटैरहरः सम्यक् शिवतां
सिपत्यादरात् वाल्मीकेर्वदनारविन्दगलितं रामायणाख्यं मधु जन्मव्याधिजरा विपत्तिमरणैः अत्यन्तसोपद्रवम् जन्मव्याधिजरा विपत्तिमरणैः अत्यन्तसोपद्रवम् संसारं सविहाय गच्छति पुमां विष्णो पदं शाश्वतम् तदुपगतसमाधसन्धियोगं सममधुरोपननार्धवाक्यबद्धं रघुवरचरितं मुनिप्रणीतं दशशिरसश्च वदं निशामयध्वम् श्रीराघवं दशरथात्मजमप्रमेयं सीतापतिं रघुकुलान्वयनत्मदीपं श्रीराघवं दशरथात्मजमप्रमेयं सीतापतिं रघुकुलान्वयरत्नदीपम् आजानुबाहुमरविन्ददलायताक्षं रामन्निशाचर विनाशकरं नमामि वैदेही सततं सुरुद्रुमतले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितम् आग्रे वासयति प्रभञ्जनसुते तत्त्वं मुनिभ्यः परं व्याख्यान्तरभरतदाधिपरिवृतं रामं भजे श्यामलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् धर्मात्मा सत्यसन्धश्च रामो दाशरथिर्यदि पौरुषे च प्रतिद्वन्द्वः शरैनं जहिरावणिं तपस्वाध्यायनिरतं तपस्वी वाग्विदां वरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम् श्रीरघुनन्दन परब्रह्मणे नमः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा अनुमन्यत्नमास्ताय दुःखक्षयकरो भव अदाहमुत्तरं देव्या पुनरुक्तः स सम्भ्रमः तव स्नेहान्नरव्याघ्रसौहार्दादनुमान्य वै अदाहमुत्तरं देव्या पुनरुक्तः स सम्भ्रमः तव स्नेहान्नरव्याघ्रसौहार्दादनुमान्य वै एवं बहुविधं वाच्यो रामो दाशरथिस्त्वया यदा मामाप्नुयाच्छीघ्रं हत्वा रावणमाहवे यदि वा मन्यसे वीरवसैकाहमरिन्दमा कस्मिंश्चित् संवृते देशे विश्रान्तस्वो गमिष्यसि मम चाप्यल्पभाग्यायाः सान्निध्यात् तव वानरा अस्य शोकविपाकस्य मुहूर्तं स्यात् विमोक्षणम् गहि यत्त्वयि विक्रान्ते पुनरागमनाय वै प्राणानामसि सन्देहो मनस्यान्नात्तसंशयः तवादर्शनजः शोको भूयो मां परितापयेतु दुःखात् दुःखपराभूतां दुर्गतां दुःखभागिनीम् अयं च वीरसन्देहस्तिष्ठतीव ममाग्रतः समाहं त्वः सहायेषु हरुवृक्षेषु हरीश्वर कदन्नु खलदुष्पारं तरिष्यन्ति महोदधिं तान् हरुवृक्षसैन्यानि तौ वानरवरात्मजौ त्रयाणामेव भूतानां सागरस्यास्य लङ्घने शक्ति स्याद्वैनतेयस्य वायोर्वा तव वानघ तदस्मिन् कार्यनिर्योगे वीरैवं दुरतिक्रमे किं पश्यति समाधानं त्वं हि कार्यविदाम्बरः काममस्य त्वमेवैकः कार्यस्य परिसाधने पर्याप्तः परवीरग्नयस्यस्ते बलोदयः बलैः समग्रैर्यदि मां हत्वा रावणमाहवे विजयीष्वां पुरीं रामो नयेतस्यात् यशस्करं
यदाहं तस्य वीरस्य वनादुपदिनाहृता रक्षसा तद्भूयादेव तदा नार्हति राघवः बलैस्तु सङ्कुलां कृत्वा लङ्कां परबलार्दनः मान्नयेद्यदि काकुत्सः तत्तस्य सदृशं भवेत् तद्यदा तस्य विक्रान्तमनुरूपं महात्मनः भवत्याः वसूरस्य तदा त्वमुपपादय तदद्दोपहितं वाक्यं प्रसृतं हेतुसंहितं निशम्याहं ततः शेषं वाक्यमुत्तरमब्रवम् देवि हर्वृक्षसैन्यानाम् ईश्वरप्लवतां वरः सुग्रीवः सत्यसम्पन्नः तवाद्ये कृतनिश्चयः तस्य विक्रमसम्पन्नाः सत्त्ववन्तो महाबलाः मनःसङ्कल्पसम्पाता निदेशे हरयस्थिताः येषान्नोपरि नादस्तान्न तिर्यक्सज्जते गतिः न च कर्मसु सीदन्ति महस्वमित तेजसः असकृत्यैर्महाभागैर्वानरैर्बलदर्पितैः प्रदक्षिणीकृता भूमिर्वायुमार्गानुसारिभिः मद्विशिष्टाश्च तुल्याश्च सन्ति तत्र वनौकसः मत्तप्रत्यवरः कश्चिन्नास्ति सुग्रीवसन्निधौ अहं तावदेह प्राप्तः किं पुनस्ते महाबलाः न हि प्रकृष्टा प्रेष्यन्ते हीतरे जनाः तदलं परितापेन देवि मन्युर्व्यपैतु ते एकोत्पातेन वै लङ्कामेष्यन्ति हर्यूतपाः मम पृष्ठगतौ तौ च चन्द्रसूर्या विवोदितौ त्वत्सकाशं महाभागे नृसिंहा वागमिष्यतः अरिघ्नं सिंहसङ्काशं क्षिप्रं द्रक्ष्यसि राघवं लक्ष्मणं च धनुष्पाणिं लङ्काद्वारमुपस्थितं न कदंश्रायुधान् वीरान् सिंहशार्दूलविक्रमान् वानराणान् वारणेन्द्राभान् क्षिप्रं द्रक्ष्यसि सङ्गतान् शैलाम्बुदनिकासानां लङ्कामलयसानुषु नद्दतां कपिमुख्यानामचिरात् श्रोष्यति स्वनम् निवृत्तवनवासं च त्वया सार्धमरिन्दमम् अभिषिक्तमयोध्यायां क्षिप्रं द्रक्ष्यसि राघवं ततो मया वाग्मिरदीनभाषिणां शिवाभिरिष्टाभिरभिप्रसादिता जगामशान्तिं मम मैथिलात्मजां तवापि शोकेन तदापि पीडिता ततो मया वाग्भिरदीनभाषिणा शिवाभिरिष्टाभिरभिप्रसादिता जगामशान्तिं मम मैथिलात्मजा तवापि शोकेन तदापि पीडिता ततो मया वाग्भिरदीनभाषिणा शिवाभिरिष्टाभिरभिप्रसादिता जगामशान्तिं मम मैथिलात्मजा तवापि शोकेन तदापि पीडिता। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे अष्टषष्टितमः सर्गः। सुन्दरकाण्डपारायणं समाप्तम्। आपदामभर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्ताय दुःखक्षयकरो भव। अद युद्धकाण्ड 50 सर्गः। नागपाशविमोक्षणम्। अधोवाच महातेजा हरिराजो महाबलः किमियं विदिता सेना मूढवाते वनौज्जले। सुग्रीवस्य वच श्रुत्वा वालिपुत्रोऽङ्गदो ब्रवीतु न त्वं पश्यसि रामं च लक्ष्मणं च महाबलं। शरजालाविशितौ वीरा उभौ दशरथात्मजौ शरतल्पे महात्मानौ शयानौ रुधिरोक्षितौ अदाब्रवीद्वानरेन्द्रः सुग्रीवपुत्रमङ्गदम्।
नानिमित्तमिदं मन्ये भवितव्यं भयेन तु विषण्णवदना ह्येते त्यक्तप्रहरणादिशः प्रपलायन्ति हरयः त्रासादुत्पुल्ललोचनाः अन्योन्यस्य न लज्जन्ते न निरीक्षन्ति पृष्ठतः विप्रकर्षन्ति चान्योन्यं पतितं लङ्घयन्ति च एतस्मिन्नन्तरे वीरो गदापानिर्विभीषणः सुग्रीवं वर्धयामास राघवं च जयाशिषा विभीषणं तं सुग्रीवो दृष्ट्वा वानरभीषणं वृक्षराजं समीपस्थं जाम्बवन्तमुवाचः विभीषणोऽयं सम्प्राप्तोऽयं दृष्ट्वा वानरर्षभाः विद्रवन्ति परित्रस्ता रावणात्मजशङ्कया शीघ्रमेतान् सुसंत्रस्तान् बहुधा विप्रदावितान् पर्यवस्थापयाख्या हि विभीषणमुपस्थितं सुग्रीवेनैव मुक्तस्तु जाम्बुवानृक्षपार्थिवः वानरान् सान्त्वयामास सन्निरुध्य प्रधावतः ते निवृत्ता पुनः सर्वे वानरास्त्यक्तसम्भ्रमाः वृक्षराजवशः श्रुत्वा तञ्च दृष्ट्वा विभीषणस्तु रामस्य दृष्ट्वा गात्रं शरैश्चितं लक्ष्मणस्य च धर्मात्मा बभूव व्यदितेन्द्रियः जलक्लिन्नेन हस्तेन तयोर्नेत्रे प्रमुज्य च शोकसम्पीडितमनारुरोध विललाप च इमौ तौ सत्त्वसम्पन्नौ विक्रान्तौ प्रियसंयुगौ इमामवस्थां गमितौ राक्षसैः कोटयोधिभिः भ्रातुपुत्रेण मेतेन दुष्पुत्रेण दुरात्मना राक्षस्या जिह्मया बुद्ध्या वञ्चिता वृजुविक्रमौ शरैरिमावलं विद्धौ रुधिरेण समुक्षितौ वसुधाया विमौ सुप्तौ दृश्यते शल्यकाविवौ ययोर्वीर्यमुपाश्रित्य प्रतिष्ठा काङ्क्षिता मया ताउभौ देशनाशाय प्रसुप्तौ पुरुषर्षभौ जीवन्नद्य विपन्नोऽस्मि नष्टराज्यमनोरथः प्राप्तप्रतिज्ञश्च रिपुः सकामो रावणकृतः एवं विलपमानं तं परिषज्य विभीषणं सुग्रीवः सत्त्वसम्पन्नो हरिराजो ब्रवीदिदं राज्यं प्राप्स्यसि धर्मज्ज लङ्कायां नात्र संशयः रावणः सह पुत्रेण सकामं नेह लप्स्यते नरुजा पीडिता वेतावुभौ राघवलक्ष्मणौ त्यक्त्वा मोहं वदिष्येते सगनं रावणं रणे तमेनं सान्त्वयित्वा तु समाश्वास्य च राक्षसं सुषेणं स्वसुरं पार्श्वे सुग्रीवस्तमुवाचः सह शूरैर्हरिगणैर्लब्धसंज्ञावरिन्दमौ गच्छत्वं भ्रातरौ गुह्य किष्किन्धां रामलक्ष्मणौ अहं तु रावणं हत्वा सपुत्रं सह बान्धवं मैथिलीमानयिष्यामि शक्रो नष्टामिव श्रियं श्रुत्वैतद्वानरेन्द्रस्य सुषेणो वाक्यमब्रवीतुं दैवासुरम् महद्युद्धमनुभूतं सुदारुणं तदा स्म दानवा देवान् शरसंस्पर्शकोविदाः निजघ्नुशस्त्रविशुदुश्चादयन्तो मुहुर्मुहुः चादयन्तो मुहुर्मुहुः तानार्तान्नष्टसंज्ञांश्च पराशुं च बृहस्पतिः विद्याभिर्मन्त्रयुक्ताभिरोषदेभिः चिकित्सति तान्यौषधान्यानयितुं क्षीरोदं यान्तु सागरं
जवेन वानरा शीघ्रं सम्पाति पनसादयः हरयस्तु विजानन्ति पार्वतीस्तामहौषधीः सञ्जीवकरणीं दिव्यां विशल्यां देवनिर्मितां चन्द्रश्च नाम द्रोणश्च क्षीरोदे सागरोत्तमीम् अमृतं यत्र मतितं तत्र ते परमौषधीम् ते तत्र निशिते देवैः पर्वते परमौषधीम् अयं वायुसुतो राजन् हनुमां तत्र गच्छतु एतस्मिन्नन्तरे वायुः मेघाश्चापि सविद्युतः पर्यस्यन् सागरे तोयं कम्पयन्निव मेदिनीं महता पक्षपातेन सर्वद्वीपमहाद्रुमाः निपेतुर्भग्नविटपाः समूला लवणाम्भसीम् अभवन्पन्नगात्रस्ता भोगिनस्तत्र वासिनः शीघ्रं सर्वाणि यादांसि जग्मुश्च लवणार्णवम् ततो मुहूर्ताद् गरुडं वैनतेयं महाबलं वानरादृशः सर्वे ज्वलन्तमिव पावकं तमागतमविप्रेक्ष्य नागास्ते विप्रदुद्रुः यैस्तौ सत्पुरुषौ बद्धौ शरभूतैर्महाबलौ ततः सुवर्णकाकुत्सौ दृष्ट्वा प्रत्यभिनन्दितः विममर्श च पाणिभ्यां मुखे चन्द्रसमप्रभे वैनतेयेन संस्पृष्टास्तयोः संरुरुहुर्वृणाः सुवर्णे च तनोस्निग्धे तयोरासु बभूवतुः तेजो वीर्यं बलं चौज उत्साहश्च महागुणः प्रदर्शनं च बुद्धिश्च स्मृतिश्च द्विगुणं तयोः तावुत्ताप्य महावीर्यौ गरुडो वासवोपमौ उभौ तौ सस्वजे हृष्टौ रामश्चैनमुवाचः भवत्प्रसादात्यसनं रावणिप्रभवं महत् आवामि हव्यतिक्रान्तौ पूर्ववद्बलिनौ कृतौ यदा तदं दशरथं यदा जञ्च पितामहं तदा भवन्तमासाद्य हृदयं मे प्रसीदति को भवान् रूपसम्पन्नो दिव्यस्रगनुलेपनः वसानो विरजे वस्त्रे दिव्याभरणभूषितः तामुवाच महातेजा वैनतेयो महाबलः पतत्तिराजप्रीतात्मा हर्षपर्याकुलेक्षणः अहं सकाते काकुत्सप्रियप्राणो बहिश्चरः गरुत्मानिह सम्प्राप्तो युवाभ्यां साह्यकारणात् असुरा वा महावीर्या दानवा वा महाबलाः स्वरश्चापि स गन्धर्वाः पुरस्कृत्य शतक्रतुं नेमं मोक्षयितुं शक्ताः शरबन्धं सुदारुणं मायाबलादिन्द्रजिता निर्मितं क्रूरकर्मणाम् एते नागा काद्रवेया तीक्ष्णदंश्राविशोल्बणाः रक्षो मायाप्रभावेन शरा भूत्वा त्वदाश्रिताः सभाग्यश्चासि धर्मश्च रामसत्यपराक्रमां लक्ष्मणेन सह भ्रात्रा समरे रिपुघातिनाम् इमं श्रुत्वा तु वृत्तान्तं त्वरमाणोऽहमागतः सहसा युवयो स्नेहाः सखित्वमनुपालयन् मोक्षितौ च महाघोरा तस्मात् सायकबन्धनात् अप्रमादश्च कर्तव्यो युवाभ्यां नित्यमेव हि प्रकृत्या राक्षसा सर्वे संग्रामे कूटयोधिनः सूराणां शुद्धभावानां भवतामार्जवं बलम् तन्न विश्वसितव्यङ्को राक्षसानां रणाजिरे एते नैवोपमानेन नित्यं जिह्वामि जिह्माहि राक्षसाः एवमुक्त्वा
कृत्वा ततो रामं सुपर्णः सुमहाबलः परिष्वज्य सुहृत्स्निग्धमाप्रष्टुमुपचक्रमे सखे राघवधर्मज्ञरिपूर्णामसि वत्सलाम् अभ्यनुज्ञातुमिच्छामि गमिष्यामि यदा सुखम् न च कौतूहलं कार्यं सखित्वं प्रति राघव कृतकर्मारणे वीरसखित्वमनुवेश्वसि बालवृद्धावशेषान् तु लङ्कां कृत्वा शरोर्मिभिः रावणं च रिपुं हत्वा सीतां समुपलप्स्यसे इत्येवमुक्त्वा वचनं सुपर्णस्येग्रविक्रमः रामं च विरुजं कृत्वा मध्ये तेषां वनौकसां प्रदक्षिणं ततः कृत्वा परिष्वज्य च वीर्यवान् जगामाकाशमाविश्य सुपर्णपवनो यथा विरुजौ राघवौ दृष्ट्वा ततो वानरयूतपाः सिंहनादंस्तदा नेदुर्लाङ्गूलान् दुदुस्तदा ततो भेरीः समाजग्नुर्मृदङ्गाश्चाप्यनादयन् दद्मुः शङ्कान् सम्प्रहृष्टाः क्ष्वेलन्त्यपि यदा पुरम् आस्फोट्य विक्रान्ता वानरा नगयोधिनः ध्रुमानुत्पाट्य विविधांस्तस्तु शतसहस्रशः विसृजन्तो महानादां स्त्रासयन्तो निशाचरान् लङ्काद्वाराण्युपाजग्मुर्योद्धुकामाप्लवङ्गमाः ततस्तु भीमस्तुमुलो निनादो बभूव शाकामृगयूदपानां क्षये निदागस्य यदाघनानां क्षये निधागस्य यदा घनानां नादस्सु भीमो नदतां निषेदे ततस्तु भीमस्तुमुलो निनादो बभूव शाकामृगयूदपानां क्षये निधागस्य यदा घनानां नादस्सु भीमो नदतां निषेदे ततस्तु भीमस्तुमुलो निनादो बभूव शाकामृगयूदपानां क्षये निदागस्य यदा गणानां नादस्सु भीमो नदतां निषेदे। इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 50 सर्गः समाप्तः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम् अनुमन्यत्नमास्ताय दुःखक्षयकरो भव। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम् अनुमन्यत्नमास्ताय दुःखक्षयकरो भव। अध श्रीरामपट्टाभिषेकसर्गः। शिरस्यञ्जलिमादाय कैकेय्यानन्दवर्धनः बभाषे भरतो ज्येष्ठं रामं सत्यपराक्रमं। शिरस्यञ्जलिमादाय कैकेय्यानन्दवर्धनः बभाषे भरतो ज्येष्ठं रामं सत्यपराक्रमं पूजिता मामिका माता दत्तं राज्यमिदं मम तद्ददामि पुनस्तुभ्यं यदा त्वमददा मम। धुरमेकाकिनान्यस्ता वृषभेन बलीयसा किशोरवद्गुरुं भारं नवोढुमहमुत्सहे वारिवेगेन महता भिन्नस्येतुरिवक्षरन्। दुर्बन्धनमिदं मन्ये राज्यचिद्रुमसंवृतं गतिं करयिवा स्वस्य हंसस्येव च वायसः नान्वेतुमुत्सहे रामां तव मार्गमरिन्दमां। यदा चारोपितो वृक्षो जातश्चान्तर्निवेशने महां च सुदुरारोरो महास्कन्दप्रसगवान्। सेर्येते पुष्पितो भूत्वा नपलानि प्रदर्शयान्
तस्य नानुभवेदर्थं यस्य हेतोः सरोप्यते येषोपमा महाबाहु त्वदर्थं वेत्तुमर्हसि यद्यस्मान्मनुजेन्द्रत्वं भक्तान् वृत्त्या न साधिहै जगदध्याभिषिक्तं त्वामनुपश्यतु सर्वतः प्रतपन्तमिवादित्यं मध्याह्नीदीप्ततेजसम् तूर्यसङ्घातनिर्घोषैः काञ्चीनूपुरनिस्वनैः मधुरैर्गीतशब्दैश्च प्रतिबुध्यस्व राघवः यादवां यावदा वर्तते चक्रं यावती च वसुन्धरा तावत्त्वमिह सर्वस्य स्यां स्वामित्वमनुवर्तय भरतस्य वचः श्रुत्वा राघः परपुरञ्जयः तदेति प्रतिजग्राहनिशसादासने शुभे ततः शत्रुघ्नवचनान् निपुणाः श्मश्रुवर्धकाः सुखहस्तासु शीघ्राश्च राघवं पर्युपासत पूर्वं तु भरते स्नाते लक्ष्मणे च महाबले सुग्रीवे वानरेन्द्रे च राक्षसेन्द्रे विभीषणे विशोदितजटस्नातः चित्रमाल्यानुलेपनः महार्हवसनो रामः तस्थौ तत्र श्रियाज्वलन् प्रतिकर्म च रामस्य कारयामास वीर्यवान् लक्ष्मणस्य च लक्ष्मीवानिक्ष्वाकुकुलवर्धनः प्रतिकर्म च सीतायाः सर्वा दशरथस्त्रियः आत्मनैव तदा चक्रुर्मनस्विन्यो मनोहरम् ततो वानरपत्नीनां सर्वासामेव शोभनं चकारयत्नात् कौसल्या प्रहृष्टा पुत्रवत्सला ततः शत्रुघ्नवचनात् सुमन्त्रो नाम सारथिः योजयित्वा विचक्रामरदं सर्वाङ्गशोभनम् अर्कमण्डलसङ्काशं दिव्यं दृष्ट्वा रथोत्तमम् आरुरोह महाबाहु रामः सत्यपराक्रमः सुग्रीवो हनुमांश्चैव महेन्द्रसदृशद्युति स्नातौ दिव्यनिभैर्वस्त्रैर्जग्मतुः शुभकुण्डलौ वराभरणसम्पन्ना ययुस्ताः शुभकुण्डलाः सुग्रीपत्न्यः सीता च द्रष्टुन्नगरमुत्सुकाः अयोध्यायां तु सचिवा राज्ञो दशरथस्य ये पुरोहितं पुरस्कृत्य मन्त्रयामासु वर्धवतु अशोको विजयश्चैव सुमन्त्रश्चैव सङ्गताः मन्त्रयन् रामवृद्ध्यर्थं नगरस्य च सर्वमेवाभिषेकार्थं जयार्हस्य महात्मनः कर्तुमर्हदरामस्य वध्यन्मङ्गलपूर्वकम् इति ते मन्त्रिणः सर्वे सन्दिश्यतु पुरोहितं नगरान्निर्ययस्तोरणं रामदर्शनबुद्धयः हरियुक्तं सहस्राक्षो रथमिन्द्र इवानगः प्रययौ रथमास्ताय रामो नगरमुत्तमम् जग्राह भरतो रश्मीन् शत्रुघ्नश्चत्रमाददे लक्ष्मणो व्यजनं तस्य मूर्ध्निसम्पर्यवीजयतु श्वेतं च वालव्यजनं जग्राह पुरतस्थितः अपरं चन्द्रसङ्काशं राक्षसेन्द्रो विभीषणः ऋषिसङ्गैस्तदाकाशे देवैश्च समरुद्गणैः स्तूयमानस्य रामस्य शुश्रुवे मधुरध्वनिः ततः शत्रुं जयन्नाम कुञ्जरं पर्वतोपमम् आरुरोह महातेजाः सुग्रीवप्लवगर्षभः
नवनागसहस्राणि ययुरास्ताय वानराः मानुषं विग्रहं कृत्वा सर्वाभरणभूषिताः शङ्खशब्दप्रनादैश्च दुन्दुभीनाञ्च निस्वनैः प्रययौ पुरुषौ याग्रस्तां पुरीं हर्म्यमालिनीं ददृशुस्ते समायान्तं राघवं सपुरःसरम् विराजमानं वपुषा रथेनातिरथं तदा ते वर्धयित्वा काकुत्स्थं रामेण प्रतिनन्दिताः अनुजग्मुर्महात्मानं भातृभिः परिवारितम् अमात्यैर्ब्राह्मणैश्चैव तदा प्रकृतिभिर्वृतः श्रिया विरुरुचे रामो नक्षत्रैरिव चन्द्रमाः सपुरोगामिभिस्तूर्यैस्तूलस्वस्तिकपाणिभिः प्रव्याहरद्भिर्मुदितैर्मङ्गलानि ययौ वृतः अक्षतञ्जातरूपञ्च गावः कन्यास्तदा द्विजाः न रामोदकहस्ताश्च रामस्य पुरतो ययुः संख्यञ्च रामः सुग्रीवे प्रभावं चानिलात्मजे वानराणां च तत्कर्म राक्षसानां च तद्बलं विभीषणस्य संयोगमाचचक्षेशमन्त्रिणां श्रुत्वा तु विस्मयं जग्मुरयोध्यापुरवासिनः द्युतिमानेतदाख्याय रामो वानरसंवृतः हृष्टपुष्टजनाकीर्णामयोध्यां प्रविवेशः ततो ह्यभ्युच्रयन् पौराः पताकास्ते गृहे गृहे ऐक्ष्वाकाद्युषितं रम्यमाससादपितुर्गृहम् अदाब्रवीद्राजसुतो भरतं धर्मणां वरम् अर्धोपहितया वाचा मधुरं रघुनन्दनः पितुर्भवनमासाद्य प्रविश्य च महात्मनः कौसल्याञ्च सुमित्राञ्च कैकेयीमभिवाद्य च यच्च मद्भवनं श्रेष्ठं साक्षोकवणिकं महत् मुक्ता वैडूर्यसङ्कीर्णं सुग्रीवाय निवेदय तस्य तद्वचनं श्रुत्वा भरतः सत्यविक्रमः पाणौ गृहीत्वा सुग्रीवं प्रविवेशतमालयं ततस्तैलप्रदीपां च पर्यङ्कास्तरकाणि च गृहीत्वा विवसुक्षिप्रं शत्रुघ्नेन प्रचोदिताः उवाच च महातेजाः सुग्रीवं राघवानुजः अभिषेकाय रामस्य दूतानाज्ञापय प्रभो सौवर्णान् वानरेन्द्राणां चतुर्दानां चतुरोघटान् ददौ क्षिप्रं स सुग्रीवः सर्वरत्नविभूषितान् यदा प्रत्यूषसमये चतुर्दां सागराम्बसाम् पूर्णैर्घटैः प्रतीक्षद्वं तदा कुरुत वानराः एवमुक्ता महात्मानो वानरा वारणोपमाः उत्पेतुर्गगनं शीघ्रं गरुडा इव शीघ्रगाः जाम्बवांश्च हनूमांश्च वेगदर्शी च वानरः वृषभश्चैव कलशान् जलपूर्णानदानयन् नदीशतानां पञ्चानां जलं कुम्भेषु च हरन् पूर्वा समुद्रात् कलशं जलपूर्णमदानयत् सुषेणः सत्त्वसम्पन्नः सर्वरत्नविभूषितं वृषभो दक्षिणात्तूर्णं समुद्रात् जलमाहरत् रक्तचन्दनशाखाभिः संवृतं काञ्चनं घटं गवयः पश्चिमात्तोयमाजहारमहार्णवात् रत्नकुम्भेन महता शीतं मारुतविक्रमः उत्तराच्च जलं शीघ्रं गरुडानिलविक्रमः आजहारसधर्मात्मा नलः सर्वगुणान्वितः ततस्तैर्वानरश्रेष्ठैरानीतं प्रेक्षतज्जलम् अभिषेकाय रामस्य शत्रुघ्नः सचिवैः सह पुरोहिताय श्रेष्ठाय सुहृद्भ्यश्च सुहृद्भ्यश्चन्यवेदयतु पुरोहिताय श्रेष्ठाय सुहृद्भ्यश्च
ततश्चन्यवेदयत्। ततः स प्रयतो वृद्धो वसिष्ठो ब्राह्मणैः सह रामं रत्नमये पीठे सहसीतन्यवेशयत्। वसिष्ठो वामदेवश्च जाबालिरदकाश्यपः कात्यायनः सुयज्ञश्च गौतमो विजयस्तदा अभ्यसिञ्चन्नरव्याघ्रं प्रसन्नेन सुगन्धिना सलिलेन सहस्राक्षं वसवो वासवं यदा ऋत्विग्भिर्ब्राह्मणैः पूर्वं कन्याभिर्मन्त्रिभिस्तदा या योदैश्च वाभ्यसिञ्चन्स्ते सम्प्रहृष्टा शनैगमैः सर्वौषधिरसैर्दिव्यैर्देवतैर्नभसिस्थितैः चतुर्भिर्लोकपालैश्च सर्वैर्देवैश्च सङ्गतैः ब्रह्मणा निर्मितं पूर्वं किरीटं रत्नशोभितम् अभिषिक्तः पुरा येन मनुस्तं दीप्ततेजसम् तस्यान्ववाये राजानः क्रमाद्येनाभिषेचिताः सभायां हेमक्लुप्तायां शोभितायां महादनैः रत्नैर्नानाविधैश्चैव चित्रितायां सुशोभनैः नानारत्नमये पीठे कल्पयित्वा यदा विधिं किरीटेन ततः पश्चाद्वसिष्ठेन महात्मना ऋत्विग्भिर्भूषणैश्चैव समयोक्ष्यत राघवः छत्रन्तु तस्य जग्राह शत्रुघ्नः पाण्डुरं शुभं श्वेतं च वालव्यजनं सुग्रीवो वानरेश्वरः अपरं चन्द्रसङ्काशं राक्षसेन्द्रो विभीषणः मालाञ्ज्वलन्तीं वपुषा काञ्चनीं शतपुष्करां राघवाय ददौ वायुर्वासवेन प्रचोदितः सर्वरत्नसमायुक्तं मणिरत्नविभूषितं मुक्ताहारं नरेन्द्राय ददौ शक्रप्रचोदितः प्रजगुर्देवगन्धर्वानुतश्चाप्सरो गणाः अभिषेके तदर्हस्य तदा रामस्य धीमतः भूमिः सस्यवती चैव फलवन्तश्च पादपाः गन्धवन्ति च पुष्पाणि बभूवु राघवोत्सवे सहस्रशतमस्वानां धेनूनां च गवान् तदा ददौ शतं वृषान् पूर्वं द्विजेभ्यो मनुजर्षभः 30,000,000हिरण्यस्य ब्राह्मणेभ्यो ददौ पुनः नानाभरणवस्त्राणि महार्हाणि च राघवः अर्करश्मिप्रतीकाशां काञ्चनीं मणिविग्रहां सुग्रीवाय स्रजदिव्यां प्रायच्छन्मनुजर्षभः वैडूर्यमणिचित्रे च वज्ररत्नविभूषिते वालिपुत्राय धृतिमानङ्गदायाङ्गदे ददौ मणिप्रवरजुष्टं च मुक्ताहारमनुत्तमम् सीतायै प्रददौ रामश्चन्द्ररश्मिसमप्रभम् अरजे वाससि दिव्ये शुभान्याभरणानि च अवेक्षमाणा वैदेही प्रददौ वायुसूनवे अवमुच्यात्मनः कण्ठाद्धारं जनकनन्दिनीम् अवैक्षत हरीन् सर्वान् भर्तारं च मुहुर्मुहुः तामङ्गितज्ञः सम्प्रेक्ष्य बभासे जनकात्मजां प्रदेहि सुभगे हारं यस्य तुष्टासि भामिनीं पौरुषं विक्रमो बुद्धिर्यस्मिन्नेतानि सर्वशः ददौ सा वायुपुत्राय तं हारमचिते क्षणाम् हनुमांस्तेन हारेण सुशुभे वानरर्षभः चन्द्रां सुचयगौरेण श्वेताभ्रेण यदाचलः ततो द्विविधमैन्दाभ्यां नीलाय च परस्तवः ततो द्विविधमैन्दाभ्यां नीलाय च परस्तपः सर्वान् कामगुणान् वीक्ष्य प्रददौ वसुधाधिपः
सर्ववानरवृद्धाश्च ये चान्ये वानरेश्वराः वासोभिर्भूषणैश्चैव यदार्हं प्रतिपूजिताः विभीषणोदसुग्रीवो हनुमान् जाम्बवांस्तदा सर्ववानरमुख्याश्च रामेणाक्लिष्टकर्मणां यदार्हं पूजिताः सर्वैः कामैरत्नैश्च पुष्कलैः प्रहृष्टमनसः सर्वे जग्मुरेव यदा गतं नत्वा सर्वे महात्मानं ततस्ते प्लवगर्षभाः विसृष्टा पार्थिवेन्द्रेण किष्किन्धामभ्युपागमन् सुग्रीवो वानरश्रेष्ठो दृष्ट्वा रामाभिषेचनं पूजितश्चैव रामेण किष्किन्धां प्राविशत्पुरीम् विभीषणोऽपि धर्मात्मा सहतैर्नैऋतर्षभैः लब्ध्वा कुलधनं राजा लङ्कां प्रायाद्विभीषणः सराज्यमखिलं शासन्यहं निहतारिर्महायशाः सराज्यमखिलं शासन्निहतारिर्महायशाः सराज्यमखिलं शासन्निहतारिर्महायशाः राघवः परमोदारः शशास परया मुदां राघवः परमोदारः शशास परया मुदाम् उवाच लक्ष्मणं रामो धर्मज्ञं धर्मवत्सलः आतिष्ठधर्मज्ञमया सहेमां गां पूर्वराजा दूषितां बलेन तुल्यं मया तं पृथुभिर्धृतायुवां तां यौवराज्ये दुरमुद्वहस्व आतिष्ठधर्मज्ञमया सहेमां गां पूर्वराज्याद्दूषितां बलेन तुल्यं मया त्वं पृथुभिर्धृतायां तौ यौवराज्ये दुरमुद्वहस्व सर्वात्मना पर्यनुनीयमानो यदा न सौमित्रिरुपैति योगं नियुज्यमानोऽपि च यौवराज्ये ततोऽभ्यषिञ्चद्भरतं महात्मा पौण्डरीकाश्वमेधाभ्यां वाजपेयेन चासकृतो अन्वैश्च विविधैर्यज्ञैरजयत्पार्थिवर्षभः राज्यं दशसहस्राणि प्राप्य वर्षाणि राघवः शताश्वमेधानाजह्रे सदस्वान् भूरिदक्षिणान् आजानुलम्बबाहुः समहास्कन्धप्रतापवान् लक्ष्मणानुचरो रामः पृथिवीमन्वपालयत् राघवश्चापि धर्मात्मा प्राप्य राज्यमनुत्तमम् ईजे बहुविधैर्यज्ञैः ससुहृज्ञातिबान्धवः ईजे बहुविधैर्यज्ञैः ससुहृज्ञातिबान्धवः सपर्यदेवन् विधवा न च व्यालकृतं भयं न व्याधिजं भयं वापि रामे राज्यं प्रशासति निर्दस्युरभवल्लोको नानर्दः कञ्चिदस्पृशत् न च स्म वृद्धा बालानां प्रेतकार्याणि कुर्वते सर्वं मुदितमेवासे सर्वो धर्मपरो भवत् राममेवानुपश्यन्तो नाभ्यहिंसन् परस्परम् आसन् वर्षसहस्राणि तदा पुत्रसहस्रिणः निरामयो विशोकाश्च रामे राज्यं प्रशासति रामो राम इति प्रजानामभवन् कथाः रामभूतं जगदभूत् रामे राज्यं प्रशासति नित्यपुष्पा नित्यफलाः त्यरवस्कन्धविसृताः काले वर्षे च पर्जन्यः सुखस्पर्शश्च मारुतः ब्राह्मणाः क्षत्रिया वैश्याः शूद्रा लोभविवर्जिताः
स्वकर्मसु प्रवर्तन्ते तुष्टाः स्वैरेव कर्मभिः आसन् प्रजधर्मरता रामे शासति नानृताः सर्वे लक्षणसम्पन्नाः सर्वे धर्मपरायणाः दशवर्षसहस्राणि दशवर्षशतानि च भातृभिः सहितः श्रीमान् रामो राज्यमकारयत् धन्यं यशस्यमायुष्यं राज्ञां च विजयावहम् आदिकाव्यमिदं त्वार्षं पुरा वाल्मीकिना कृतं यः पठे शृणुयाल्लोके नरः पापात् विमुच्यते पुत्रकामां सुपुत्रान् वै धनकामो धनानि च लभते मनुजो लोके श्रुत्वा रामाभिषेचनम् महीं विजयते राजा रिपुं चाप्यधि तिष्ठति राघवेन यदा माता सुमित्रा लक्ष्मणेन च भरतेनेव कैकेयी जीवपुत्रास्तदा स्त्रियः भविष्यन्ति सदानन्दाः पुत्रपौत्रसमन्विताः श्रुत्वा रामायणमिदं दीर्घमायुश्च विन्दति रामस्य विजयं चैव सर्वमक्लिष्टकर्मणः शृणोति य इदं काव्यमार्षं वाल्मीकिना कृतम् श्रद्ददानो जितक्रोधो दुर्गान्यतिरत्यसौ समागमं प्रवासान्ते लभते चापि बान्धवैः पार्थितां शवरान् सर्वान् प्राप्नुयादिह राघवात् श्रवणेन सुराः सर्वे प्रीयन्ते सम्प्रशृण्वताम् श्रवणेन सुराः सर्वे प्रीयन्ते सम्प्रशृण्वताम् विनायकाश्च शाम्यन्ति गृहे तिष्ठन्ति यस्य वै विजयेति महीं राजा प्रवासे स्वस्तिमान् व्रजेतु श्रियो रजस्वला श्रुत्वा पुत्रान् सूयुरनुत्तमान् पूजयंशवटंश्चेममितिहासं पुरातनं सर्वपापात् प्रमुच्येत दीर्घमायुरवाप्नुयात् प्रणम्य शिरसा नित्यं श्रोतव्यं क्षत्रियैर्द्विजात् ऐश्वर्यं पुत्रलाभश्च भविष्यति न संशयः रामायणमिदं कृष्णं शृण्वतः पठतः सदा प्रीयते सततं रामः स हि विष्णुः सनातनः आदिदेवो महाबाहुर्हरिर्नारायण प्रभुः आदिदेवो महाबाहुर्हिरिर्नारायण प्रभुः साक्षाद् रामो रघुश्रेष्ठः शेषो लक्ष्मण उच्यते कुटुम्बवृद्धिं धनधान्यवृद्धिं श्रियश्च मुख्या सुखमुत्तमं च श्रुत्वा शुभं काव्यमिदं महार्दं प्राप्नोति सर्वां भुवि चार्धसिद्धिं कुटुम्बवृद्धिं धनधान्यवृद्धिं श्रियश्च मुख्या सुखमुत्तमं च श्रुत्वा शुभं काव्यमिदं महार्दं प्राप्नोति सर्वां भुवि चार्धसिद्धिं कुटुम्बवृद्धिं धनधान्यवृद्धिं श्रियश्च मुख्या सुखमुत्तमं च श्रुत्वा शुभं काव्यमिदं महार्दं प्राप्नोति सर्वां भुवि चार्धसिद्धिम् आयुष्यमारोग्यकरं यशस्यं सौभ्रातृकं बुद्धिकरं सुखं च श्रोतव्यमेतन्नियमेन सद्भिद्राख्यानमोजस्करमृद्धिकामैः आयुष्यमारोग्यकरं यशस्यं सौभ्रातृकं बुद्धिकरं सुखं च श्रोतव्यमेतन्नियमेन सद्भिः आख्यानमोजस्करवृद्धिकामैः आयुष्यमारोग्यकरं यशस्यं सौभ्रातृकं बुद्धिकरं सुखं च श्रोतव्यमेतन्नियमेन सद्भिराख्यानमोजस्करवृद्धिकामैः एवमेतत्पुरावृत्तमाख्यानं भद्रमस्तु वः प्रव्याहरतविश्रब्दं बलं विष्णो प्रवर्धतां देवाश्च सर्वे तुष्यन्ति ग्रहणात् श्रवणात् तदा रामायणस्य श्रवणात् तुष्यन्ति पितरस्तदा
वक्ष्या रामस्य ये चैमां संहितामृषिणा कृतां लेखयन्तीह च नरास्तेषां वासस्त्रिविष्टपे भक्त्या रामस्य ये चैमां संहितामृषिणा कृतां लेखयन्तीह च नराः तेषां वासस्त्रिविष्टपे भक्त्या रामस्य ये चैमां संहितामृषिणा कृतां लेखयन्तीह च नराः तेषां वासस्त्रिविष्टपे इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां युद्धकाण्डे श्रीरामपट्टाभिषेको नाम 31 सर्गः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा अनुमन्यत्नमास्ताय दुःखक्षयकरो भव। एवमेतत्पुरावृत्तम् आख्यानं भद्रमस्तु वः प्रव्याहरत विस्रब्धं बलं विष्णो प्रवर्धतां लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः। येषामिन्दीवरस्यामो हृदये सुप्रतिष्ठितः काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी देशोऽयं क्षोभरहितो ब्राह्मणाः सन्तु निर्भयाः कावेरी वर्धतां काले काले वर्षतु वासवः श्रीरङ्गनाथो जयसु श्रीरङ्गश्रीश्च वर्धताम् श्रीरङ्गनाथो जयतु श्रीरङ्गश्रीश्च वर्धताम्। स्वस्ति प्रजाभ्य परिपालयन्तां न्याय्येन मार्गेण महिषाः गोब्राह्मणेभ्यः सुमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। मङ्गलं कौशलेन्द्राय महनीयगुणाब्धये चक्रवर्तितनूजाय सार्वभौमाय मङ्गलम्। वेदवेदान्तवेद्याय मेघश्यामलमूर्तये पुंसां मोहनरूपाय पुण्यश्लोकाय मङ्गलम्। विश्वामित्रान्तरङ्गाय मिथिलानगरीपतेः भाग्यानां परिपाकाय भव्यरूपाय मङ्गलम्। पितृभक्ताय सततं भ्रातृभिः सह सीतया नन्दिताखिललोकाय रामभद्राय मङ्गलम्। त्यक्षसाकेतवासाय चित्रकूटविहारिणे सेव्याय सर्वयमिनां धीरोदाराय मङ्गलम्। सौमित्रिणा च जानक्या चापबाणासिधारिणे संसेव्याय सदा भक्त्या स्वामिने मम मङ्गलम्। दण्डकारण्यवासाय खण्डितामरशत्रवे रुद्रराजाय भक्ताय मुक्तिदायास्तु मङ्गलम्। सादरं शबरी दत्तफलमूलाभिलाषिने सौलभ्यपरिपूर्णाय शत्रोद्रिक्ताय मङ्गलम्। हनुमत्समवेताय हरीशाभीष्टदायिने वालिप्रमदनायास्तु महाधीराय मङ्गलम्। श्रीमते रघुवीराय सेतोल्लङ्घितसिन्धवे जितराक्षसराजाय रणधीराय मङ्गलम्। आसाद्यनगरीं दिव्यामभिषिक्ताय सेतये राजाधिराजराजाय रामभद्राय मङ्गलम्। मङ्गलाशासनपरै मदाचार्यपुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम्। मङ्गलाशासनपरैर्मदाचार्यपुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम् अनुमन्यत्नमास्ताय दुःखक्षयकरो भव। यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत्
तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तमः। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। श्रीमन्नारायणायेति समर्पयामि। सर्वं श्रीकृष्णार्पणमस्तु। श्रीरघुनन्दनपरब्रह्मणे नमः। ॐ शान्तिः शान्तिः शान्तिः। अथ मन्युसूक्तः। ॐ यस्ते मन्यो विदध्वज्रसायकसह भोजः पुष्यति विश्वमानुषक् साह्यामदासमार्यं त्वया आयुजा सहस्रकृतेन सहसा सहस्वता। मन्युरिन्द्रो मन्युरेवासदेवो मन्युर्होता वरुणो जातवेदाः। मन्युं विषयीलते मानुषीर्याः पाहि नो मन्यो तपसा सजोषाः। अभीहि मन्यो तव सस्तवीयान् तपसा युजा विजहि शत्रून्। अमित्रः वृत्रः दस्युहा स विश्वावसून्या भरात्वन्नः। त्वं हि मन्यो अभिभूत्योजा स्वयंभोर्भामो अभिमातिशाः। विश्वचर्षणिः सहुरिः सह आवानस्मास्वोजप्रतनासु देहि। अभागः सन्नपपरेतो अस्मि तव क्रत्वा तविशस्य प्रचेतः। तन्त्वा मन्यो अक्रतुर्जहीलाहं स्वातनोर्बलदेयाय मेहि। अयन्ते अस्म्युहमेह्यर्वान् प्रतीचीनः सहुरे विश्वधायः। मन्यो वज्रन्नभिमामा ववृस्वहना वदस्योन् ऋतवोऽध्यापेः। अभिप्रेहि दक्षिणतो भवामेधा वृत्राणि जङ्गनावभूरि। जुहोमि ते धरुणं मध्वो अग्रमुपा उपां सुप्रतमापि भावां। त्वया मन्यो सरधमारुजन्तो हर्षमानाशो दृशिता मरुत्वः। तिग्मेशव आयुधा शंसिसानाम् अभिप्रयन्तु नरो अग्निरूपाः। अग्निर्वमन्यो द्विषितः सहस्वसेनानीर्णः सहुरे हूतयेधि। हत्वा यशत्रून् विभजस्व वेदवोजोमिमानो विमृदोऽनुदस्व। सहस्वमन्यो अभिमातिमस्मे रुजन् मृणन् प्रमृणन् पेहि शत्रून्। उग्रन्ते पाजो नन्वारुरुद्रे वसेवसन्नयस एकजत्वम्। एको बहूनामसि मन्यवीलितो विषं विषये। एको बहूनामसि मन्यवीलितो विषं विषयुदये शंसिसाधि। अकृत्वरुक्त्वया आयुजा वयन्ध्युमन्तं घोषं विजयाम कृण्महे। विजेशकृदिन्द्र इवानमब्रवोऽस्माकं मन्यो अधिपा भवेह। प्रियन्ते नाम सहुरे गृणीमसि विद्मातमुस्सय्यद आबभूता। आभूत्या सहजा वज्रसायकसहोऽभिवर्ष विभूत उत्तरम्। क्रत्वा नो मन्यो सहमेद्येधि महाधनस्य पुरुहूत संसृजि। संसृष्टं धनमभयं समाकृतमस्मभ्यं दत्तां वरुणश्च मन्युः। भियं ददाना हृदयेषु शत्रवः पराजितासो अपनिलयन्तां। धन्वनागा धन्वना जिञ्जयेम धन्वना तीव्रा समदो जयेम। धनुःशत्रोरपकामं कृणोति धन्वना सर्वा प्रदिशो जयेम। ॐ शान्ता पृथिवी शिवमन्तरिक्षं द्यौर्नो देव्यभयन्नो अस्तु।
शिवादिश प्रदिश बुद्धिशो न आपो विश्वतः परिपान्तु सर्वतः शान्तिः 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 आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत्प्रचोदयात् असाध्यसाधकस्वामिन् असाध्यं तव किं वद रामदूतकृपा सिन्धो मत्कार्यं साधय प्रभो आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन् यत्नमास्थाय दुःखक्षयकरो भव आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन् यत्नमास्ताय दुःखक्षयकरो भव असाध्यसाधकस्वामिन् असाध्यं तव किं वद रामदूतकृपां सिन्धो मत्कार्यं साधय प्रभो ॐ शान्तिः शान्तिः शान्तिः।